तत्पुरुषाय विद्महे महासेनाय धीमहि तन्नः षण्मुख प्रचोदयात् तन्नः षण्मुख प्रचोदयात्। ॐ तत्पुरुषाय विद्महे महासेनाय धीमहि तन्नः षण्मुख प्रचोदयात् तन्नः षण्मुख प्रचोदयात्। ॐ तत्पुरुषाय विद्महे महासेनाय धीमहि तन्नः षण्मुख प्रचोदयात् तन्नः षण्मुख प्रचोदयात्। ॐ तत्पुरुषाय विद्महे महासेनाय धीमहि तन्नः षण्मुख प्रचोदयात् तन्नः षण्मुख प्रचोदयात्। ॐ तत्पुरुषाय विद्महे महासेनाय धीमहि तन्नः षण्मुख प्रचोदयात् तन्नः षण्मुख प्रचोदयात्। ॐ तत्पुरुषाय विद्महे महासेनाय धीमहि तन्नः षण्मुख प्रचोदयात् तन्नः षण्मुख प्रचोदयात्। ॐ तत्पुरुषाय विद्महे महासेनाय धीमहि तन्नः षण्मुख प्रचोदयात् तन्नः षण्मुख प्रचोदयात्। ॐ तत्पुरुषाय विद्महे महासेनाय धीमहि तन्नः षण्मुख प्रचोदयात् तन्नः षण्मुख प्रचोदयात्। ॐ तत्पुरुषाय